देवी नारायणीयं दशकं 24। देवी त्वया बाष्कलदुर्मकादे दैत्येषु वीरेषु रणे गतेषु सद्वाक्यतस्त्वाम् अनुनेतु कामः मोघप्रयत्नो महिषश्चुकोप त्वां कामरूपकुरपुच्छशृङ्गैः नानास्त्रशस्त्रैश्च भृशं प्रहर्ता गर्जन् विनिर्दन् प्रकसन् दरित्रीं प्रकम्पयंश्चासुरराड्युयोध जपारुणाक्षी मधुपानतुष्टा त्वं चारिणारेर्महिषस्य कण्ठं चित्वा शिरो भूमितले निपात्य रणाङ्गणस्था विबुधैस्तुता मातस्त्वया नो विपदो निरस्ता अशक्यमन्यैरिदमद्भुताङ्गी ब्रह्माण्डसर्गस्थितिनाशकर्त्रीं कस्त्वां जयेत्केन कथं कुतो वा विद्यास्वरूपासि महेशि यस्मिन् स वै परेषां सुखदकविश्च त्वं वर्तसे यत्र सदा अपि अविद्यास्वरूपिणी स त्वदमपशु स्यात् कृपाकटाक्षास्तव देवि यस्मिन् पतन्ति तस्यात्मजवित्तधाराः यच्छन्ति सौख्यं न पतन्ति यस्मिन् त एव दुःखं ददतोऽस्य नूनम् पश्याम नित्यं तव रूपमेतत् कथाश्च नामानि च कीर्तयाम नमाम मूर्ध्ना पदपङ्कजे ते स्मराम कारुण्यमहाप्रवाहम् त्वमेव मातासि दिवौकसाम्नः नान्या द्वितीया हि तदा न दक्ष अन्ये सुता वा तव सन्ति नो वा न रक्षिता नस्त्वदृते महेशी क्व त्वं वया क्वेति विचिन्त्य सर्वं क्षमस्व नो देवि अपराधजालं यदा यदा नो विपदो भवन्ति तदा तदा पालय पालयास्मान् इति स्तुवत्सु त्रिदशेषु सद्यः कृपाश्वनेत्रैव तिरोददात ततो जगद्देवि विभूतिपूर्णं बभूव धर्मिष्ठसमस्तजीवं त्वां संस्मरेयं न च वा स्मरेयं विपत्सु मा विस्मर मां विमूढं रुदन् बिडालाद्भगवन्न किञ्चित् शक्नोमि कर्तुं शुभदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते अयि गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोदिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हे सितिकण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकवर्धिनि शैलसुते जय आदिपराशक्ति की जय।